इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका कामना झा। आदौ मुख्यवार्ताः। समग्र राष्ट्रम् अद्य संविधान दिवसम् आमान्यति। अंगीकृतस्य संविधानस्य अद्य 75तमः वार्षिक दिवसो वर्तते। प्रधानमन्त्री सर्वोच्च न्यायालये आयोजितं संविधान दिवस समारोहं सम्बोधितवान्। राष्ट्रपतिः द्रौपदी मुर्मुः संसद उभे सदने सम्बोधयन्ती नागरिकैः आग्रहं कृतवती यत् ते संवैधानिक आदर्शानाम् अनुपालनं कुर्युः इति। केन्द्र प्रशासनेन 15 राज्येभ्यः आपत्तिशमनाय क्षमता निर्माण परियोजनाभ्यः च 15,100 कोटि रूप्यकाणि अनुमोदितानि। राष्ट्रपतिः द्रौपदी मुर्मुः मुम्बईनगर्याम् 2008 वर्षे नवम्बर मासे 26 दिनाङ्के जाते आतंकी आक्रमणे हुतिङ्गतेभ्यः वीरभटेभ्यः श्रद्धाञ्जलिं समर्पितवती। कथितवती यत् भारतम् आतंकवादस्य शमनाय प्रतिबद्धम् अस्ति इति। अपि च देशेन अद्य राष्ट्रिय दुग्ध दिवसः आमान्यते। डॉक्टर वर्गीस कुरियन इत्यस्य अद्य 3,100तमी जयन्ती अस्ति, यो हि भारते श्वेतक्रान्तेः जनकः कथ्यते। अथ वार्ताः विस्तरेण। अंगीकृतस्य संविधानस्य अद्य 75तमः वार्षिक सम्पूर्ति दिवसो वर्तते। प्रशासनेन अत्रावसरे अद्य आरभ्य एकवर्षपर्यन्तं प्रचल्यमानस्य समारोहस्य प्रारम्भः कृतः। अयं समारोहः समग्र देशे आयोज्यते। अवधेयं वर्तते यत् संविधानसभया 49+19तमे वर्षे नवम्बर मासस्य 26 दिनाङ्के संविधानम् अंगीकृतम्। तत्पश्चात् 15+19तमे वर्षे जनवरी मासस्य 26 दिनाङ्के क्रियान्वितं जातम्। अत्रावसरे राष्ट्रपतिः द्रौपदी मुर्मुः संविधान सदनस्य केन्द्रीय कक्षे आयोजितम् एकं भव्यं कार्यक्रमं सम्बोधितवती यत् भारतीय संविधानम् एकं जीवितं प्रगतिशीलं च ग्रन्थ रत्नं वर्तते, यस्य माध्यमेन भारतदेशेन सामाजिक न्याय समावेशी विकासयोः लक्ष्याः प्राप्ताः। एतद् अनन्तरं राष्ट्रपतिः जनैः आग्रहं कृतवती यत् ते संवैधानिक आदर्शानाम् अनुपालनं कुर्युः इति। संविधान के प्रति युवाओं में उत्साह को देखकर हम सब देश के भविष्य के प्रति आश्वस्त हो सकते हैं। मैं सभी देशवासियों से अनुरोध करती हूँ कि वे हमारे संवैधानिक आदर्शों को अपने आचरण में डालें, मूल कर्तव्यों का पालन करें तथा वर्ष 2047 तक विकसित भारत के निर्माण के राष्ट्रीय लक्ष्य के प्रति समर्पण के साथ आगे बढ़े। राष्ट्रपतिः अग्रे अवदत् यत् भारतीय संविधानस्य प्रस्तावनायां न्याय, स्वतन्त्रता, समानता, बन्धुत्वानाम् आदर्शः समङ्गीकृताः। स्वकीय सम्बोधने राष्ट्रपतिः 15 महिला सदस्यानां योगदानम् अपि स्मृतवती। एतासां महिलानां संविधानसभायां महत्वपूर्णं भूमिकाः आसन्। वुमेन लेड डेवलपमेंट की सोच को यथार्थ रूप देना सामाजिक न्याय के संवैधानिक आदर्शों को प्राप्त करने के लिए अनिवार्य है। नारी शक्ति बंधन अधिनियम द्वारा हमारे लोकतंत्र में महिला सशक्तिकरण के एक नए युग की शुरुआत की गई है। एतदनु उपराष्ट्रपतिः जगदीप धनखड़ः प्रोक्तवान् यत् अयं संविधानस्य 75तमः दिवसः भविष्याय बृहत्तमं सोपानं वर्तते। इयं विश्वस्य बृहत्तमाय गतिशीलाय लोकतन्त्राय महत्वपूर्णा उपलब्धिः विद्यते। अत्र अन्तरे लोकसभाध्यक्षः ओम बिर्लाः निज सम्बोधने अकथयत् यत् भारतीय संविधानस्य देशस्य नागरिकाणां वर्षाणां तपसः योगदानस्य प्रतिभायाः शक्यतेः च परिणाम विद्यते। हमारा संविधान हमारे वर्षों की तप, त्याग, विद्वता, सामर्थ्य और क्षमता का परिणाम है। इसी केंद्रीय कक्ष में लगभग 3 वर्षों के कठिन परिश्रम के बाद उन्होंने देश की भौगोलिक और सामाजिक विविधताओं को एक सूत्र में बांधने वाला संविधान बनाया।
कार्यक्रमस्य वेलायां राष्ट्रपतिः एकस्याः स्मारकमुद्रायाः एकस्य प्रेष्यचिट्टिकायाः च अनावरणं कृतवती। अस्मिन् संविधानदिवसावसरे प्रधानमन्त्री नरेन्द्र मोदी, केन्द्रीयमन्त्रिणः, विपक्षदलस्य नेतारः, अन्ये च जनाः सम्मिलिताः अभवन्। प्रधानमन्त्री अस्मिन् अवसरे समेभ्यः नागरिकेभ्यः शुभकामनाः प्रदत्तवान्। उक्तवान् च यत् संविधान राष्ट्रस्य मार्गदर्शकत्वेन अस्ति। तत्रैव नवदिल्ल्यां सर्वोच्चन्यायालये आयोजिते समारोहे भारतस्य मुख्य न्यायाधीशः राजीव खन्नः समारोहं सम्बोधितवान्। अवधेयं वर्तते यत् अद्य संविधानदिवसस्य 75तमे वर्ष अवसरे राष्ट्रपतिः द्रौपदी मुर्मुः संस्कृतभाषायाम् अनूदितां संविधानप्रतिं विमोचितवती। संस्कृतवार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। राष्ट्रपतिः द्रौपदी मुर्मुः मुम्बईनगर्याम् 2008 वर्षे नवम्बर मासे 26 जाते आतंकी आक्रमणे हुतिङ्गतेभ्यः वीरभटेभ्यः श्रद्धाञ्जलिं समर्पितवती। राष्ट्रपतिः एकस्मिन् सामाजिक सन्देशपटले उक्तवती यत् राष्ट्रं तेभ्यः समग्रेभ्यः सुरक्षाकर्मिभ्यः नमनं समर्पयति ये देशवासिनां रक्षणार्थं निजप्राणान् अत्यजन्। अग्रे कथितवती यत् भारतम् आतङ्कवादस्य शमनाय प्रतिबद्धम् अस्ति इति। तत्रैव मुम्बईनगर्यां महाराष्ट्रस्य राज्यपालः CP राधाकृष्णन् इत्येषः मुख्यमन्त्री एकनाथ शिन्देः, उपमुख्यमन्त्रिणौ देवेन्द्र फडणवीसः, अजित पवारः च अद्य मुम्बई आतङ्की आक्रमणस्य 16तमे वर्षे वीरसैनिकेभ्यः श्रद्धाञ्जलिं समर्पितवन्तः। अस्मिन् एव दिवसे पाकिस्तान धारितेन लश्कर-ए-तैय्यबा इत्यनेन 10 युतेन आतंकी समूहेन आक्रमणं कृतं, यस्मिन् 66,100 जनाः दिवङ्गताः, 30 जनांश्च व्रणिताः अभवन्। देशेन अद्य राष्ट्रिय दुग्धदिवसः आमान्यते। डॉक्टर वर्गीस कुरियन इत्यस्य अद्य 3,100तमी जयन्ती अवसरे यो हि भारते श्वेतक्रान्तेः जनकः कथ्यते। अत्रावसरे नवदिल्ल्यां मत्स्यपालन, पशुपालन, दुग्धोत्पादन मन्त्रालयः एकं समारोहम् आयोजितम्। एतस्मिन् समारोहे केन्द्रीय मत्स्य पशुपालन मन्त्री राजीव रंजन सिंहः भागं स्वीकृतवान्। केन्द्र प्रशासनेन 15 राज्येभ्यः आपत्तिशमनाय क्षमता निर्माण परियोजनाभ्यः च 15,100 कोटि रूप्यकाणि अनुमोदितानि। केन्द्रीय गृहमन्त्रिणः अमित शाहस्य अध्यक्षतायाम् एकया उच्चस्तरीय समित्याः अस्मै कोषाय स्वीकृतिः प्रदत्ता। एषा समितिः 8 पूर्वोत्तर राज्येभ्यः 8,70,300 कोटि रूप्यकाणि, उत्तराखण्ड हिमाचल प्रदेशाभ्यां 39,100 कोटि रूप्यकाणि, महाराष्ट्राय केरलाभ्यां भूयो अपि 70 कोटि रूप्यकाणि, तमिलनाडु पश्चिम बंगालभ्यां 500 कोटि रूप्यकाणि आवंटितानि। निर्वाचन आयोगः अद्य राज्यसभायाः 6 आसनेभ्यः उपनिर्वाचनस्य घोषणां विहितवान्, येषु 3 आसनानि आन्ध्रप्रदेशस्य अस्ति। मुख्यवार्ताः पुनः एकवारम्। समग्र राष्ट्रम् अद्य संविधानदिवसम् आमान्यति। अंगीकृतस्य संविधानस्य अद्य 75तमः वार्षिकदिवसो वर्तते। प्रधानमन्त्री सर्वोच्च न्यायालये आयोजिते संविधान दिवस समारोहं सम्बोधितवान्। इति वार्ताः।